श्रीगणेशाय नमः श्री नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिं द्वादशन्तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्रं यः पठेन्नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद्गणतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण च लभते नात्र संशयः अष्टभ्यौ ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कष्टनाशनम् गणपतिस्तोत्रं सम्पूर्णम् ओ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिर्व्यक्षेमदेवहितै यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 हरिः ओ ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षाद् आत्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदन्त्व जायते सर्वं जगदि दन्त्वत्तस्तिष्ठति सर्वं जगदिदन्त्वलयमेष्यति सर्वं जगदिदन्त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वाय योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेणु हृद्धम् एतत्तवमनुस्वरूपं गतारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सैषा गणेशविद्या गणकऋषिः मिश्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदञ्च वरदं हस्तैर्बिभ्राणम् मूषकध्वजं रक्तल्लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगंधानुलिप्तांगं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतञ्च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायतीयो नित्यम् स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः अथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापन्नाशयति प्रातरधिया नो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षञ्च विन्दति इदम् अथर्वशीर्षम् अशिष्यायन देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् काममधीते तं तमनेन साधयेत् अनेन गणपतिम् अभिषिञ्चति स वाग्मी भवति चतुर्थ्यान्मनश्नन् जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्साजसमिद्भिर्यजति स सर्वल्लभते स सर्वल्लभते अष्टौ ब्राह्मणान् सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद् भवति य एवं वेद इत्युपनिषत् ॐ सहनाववतु सह सहवीर्यं भुनक्तु सह वीर्यं कर्वावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्तिः ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः देवहितं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्षोऽष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शां तिः शान्तिः भीमरूपी महारुद्रा वज्रहनुमानमारुति वनारी अञ्जनीसूता रामदूता प्रभञ्जना महाबली प्राणदाता सकळा उठवी बले सौख्यकारी दुःखहारी दूतवैष्णवगायका दीननाथा हरिरूपा सुन्दरा जगदन्तरा पातालदेवता हन्ता भव्य लेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचली बाहो आवेशे लोटला पुढे कालाग्नि कालरुद्राग्नी देखता कापति भये ब्रह्माण्डे मायली आवळे दन्तपङ्ग नेत्राग्नि चालिल्या ज्वाला भृकुटी ताठिल्या बे पुच्छते मुरडिले माथा किरीटी कुण्डले बरी सुवर्णकटिका सोटी घण्टा किंकिणीनागरा ठकारे थारे पर्वतायसा नेटका पाहता मूठे महाविद्युल्लते परी कोटि च कोटि उड्डाणे झेपावे उत्तरे कडे मन्द्राद्रिसारिखा द्रोणु क्रोधे उत्पाटिला बले आनिला मागुती नेला आला गेला मनोगति मनासी टाकिले मागे गतिशी तुलना नसे ये होत जातसे, तयासी तुलना कैसी मेरु धा धाकुटे, ब्रह्माण्डा भोवते वेढे वज्रपुच्छे कु शके तयासी तुलना कैची ब्रह्मांडी पाहता नसे डोला डोळा सूर्य मंडला वाढता वाढता वाढ़े भेदिले शून्यमण्डला धनधान्य पशु पुत्र पौत्र समग्रही पावती रूप पावतीरूपविद्यादि स्तोत्रपाठे करुणीया भूतप्रेतसम्बन्धादि रोगव्याधिसमस्त नाशति तूटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोकी लाभली शोभली बली दृढदेहो निस्सन्देहो संख्याचन्द्रकला गुणे रामदासी अग्रगणु कपिकुलासिमण्डणू रामरूपी अन्तरात्मा दर्शने दोष नाशती इति श्रीरामदासकृतं सङ्कटनिरसनं मारुतिस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकर्षिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद् श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः अथ ध्यानम् ध्यायेदाजानुबाहं धृतशरधनुषं बद्धपद्मासनस्थम् पीतं वासो वसानं प्रसन्नम् प्रसन्नं नीरदाभम् नानालङ्कारदीप्तं दधतमुरुजटां मण्डनं रामचन्द्रम् इति चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पूसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामो रामौ राजीवलोचनम् जानकी लक्ष्मणोपेतं जटामुगुटमण्डितं सासितू न धनुर्बाणपाणिन्नरान्तकं स्वलीलया जगत्रातुम् आविर्भूतमजं विभुं रामरक्षां पठे प्राज्ञः पापघ्नीं सर्वकामदां शिरोमी राघवः पातु फालन्दशरथात्मजः कौसल्ये यो दृशौ पातु घ्राणं पातु मखत्राता मुखौ सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्नजित् मध्यं पातु खरध्वंसी नाभिञ्जाम्बवदाश्रयः कटी पातु सक्थिनी हनुमत्प्रभुः उरूरघूत्तमः पातु रक्षः कुलविनाशकृत् जानुनीसेतुकृत्पातु जङ्घे दशमुखान्तकः पादौ विभीषणः श्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षायः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितौ रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगज्जैत्रेकमन्त्रेण रामनामनाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदै यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान्यथा स्वप्ने राम रक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः विराम विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामश्रीमान्सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायेतान्नो रघुत्तमौ धनुषा विशुस्पृशा वक्षया शुभनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथिशूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभ श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपे नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यैर्न ते संसारिणो नरः रामौ लक्ष्मणपूर्वजौ रघुवरौ सीतापतिं सुन्दरं काकुत्स्थौ करुणार्णवौ गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रौ सत्यसन्धन् दशरथतनयौ श्यामलौ शान्तमूर्तिं वन्दे लोकाभिरामौ रघुकुलतिलकौ राघवौ रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम श्रीराम रामभरताग्रज राम राम श्रीराम रामरणकर्कशराम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालुर्नान्यञ्जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामौ रणरङ्गधीरं राजीवनेत्रौ रघुवंशनाथं कारुण्यरूपं करुणाकरन्तौ श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवमारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजमानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तौ राम, राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारौ सर्वसम्पदां लोकाभिरामौ श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवबीजानां मर्जनौ सुखसम्पदां तर्जनयमदूतानां रामरामेति गर्जनम् रामो राजमणिः सदा विजयते रामौ रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरौ रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनाम तत्तुल्यौ रामनामवरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम् श्रीसीतारामचन्द्रार्पणमस्तु